अस्मि आगच्छतु उपविशतु कुशलं वा कुशलं भवती आं कुशलं किं करोतु कार्यमस्ति गृहं जलं स्वीकरोतु धन्यवादः आवश्यकं वा मस्त चायं पिबति वा मस्त इदानीं किञ्चिदेव मस्त इदानीं स्वीकरोतु किं कार्यमस्ति आपणम् आनेतुं गच्छामि आगच्छतु वा आपणे वा किम् आनीतुं कङ्कणं तिलकं मणिहारः एवं वा अद्य मास्तु श्वः गच्छामः वा किमर्थं गृहे कार्यमस्ति बहु अस्ति वा आम् अस्तु श्वः आगच्छति वा श्वः आगच्छामि श्वः आगच्छति वा आगच्छामि अहं गच्छामि श्वः गच्छामः राम राम पुनः मिलामः राम राम पुनः मिलामः